हरि ओम नमो नमः सर्वान् आत्मीय बंधुन भगिनी च सर्वाः प्रणम्य साप्ताहिकः यः वक्तव्य विषयः अस्माकं कोरोना विषाणु निवारणोपायाः अयं विषयः तदर्थमेव चिन्तितः वयं सर्वेपि जानीमः यत् खलु साम्प्रतं महामारी एषः रोगः प्रचण्डः एषः रोगः अत्यन्तः भयङ्करः अत्यन्तेन वेगेन एषः प्रसरितः सन् व्यापृतः भवति। यदि अस्य रोगस्य निवारणोपायः तदनुसारञ्च आचरणं यदि अस्माभिः न कृतं स्यात् तदा कल्पना एव खलु, परमात्मा कदापि अस्माकं सर्वेषां कृते मनसि एतादृशः विचारः अपि न संस्थापयेत्, न आगच्छेयुः, यतोहि अस्माकं तु मनसि सर्वथा सर्वे सन्तु निरामयाः। विश्वकल्याणस्य अस्माकं मनसि सर्वथा भावः सन्निहितः एव वर्तते। अस्माकं मनसि अयं निजः परो वित्ति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। अतः किं कथयामः, वयं तु उदात्तचरिताः, अस्माकं देशस्य नाम एव भारत, भारत, भारत। तथापि साम्प्रतं समागतं यद् दुःखं, समागतोऽयं रोगः, तत्र तु सावधानेन भाव्यं। यदि वयं रोगे शत्रुषु च सावधानाः न भवामः तदा रोगस्यापि अतिक्रमणं, रोगः अपि प्रसृतः भवति। शत्रोः विषयेपि तथैव खलु, रोगः एव शत्रुः, रोगो हि शत्रुः। अतः चिन्तनीयं। तर्हि किं चिन्तनीयं? तर्हि कोरोना विषाणुनिवारणहेतवे आध्यात्मिकदृष्ट्या चिन्तनीयं, तथैव च अस्माभिः अनवधानतया सावधानतया तस्य रक्षणोपायाः अपि चिन्तनीयाः। प्रथमं तावत् वयं चिन्तनं कुर्मः, यतोहि वयं भारतीयाः अध्यात्म चित्ताः, अध्यात्मकर्मणि अस्माकं मनः अधिकाधिकं संलग्नमस्ति। अतः सर्वप्रथमं तु किं करणीयं? सर्वप्रथमं वयं यदि चिन्तयामः तदा प्रार्थना एव उत्तमाति उत्तमम्। अस्माकं कृते एतत् बहु उत्तमम्, अत्युत्तमं किन्तु साधनमस्ति। प्रार्थनायां यथा वेदेषु कृमिसंहारसूक्तं, तस्य कृमिसंहारसूक्तस्य पठनं, तथैव भद्रसूक्तं, शान्तिसूक्तं, रुद्रसूक्तम्, इमानि सूक्तानि प्रतिदिनम् आसायम् उत वा सायं प्रातः यथावसरं वयं सूक्तपठनं कुर्वन्तः परमात्मानं प्रार्थयामः, परमात्मन् विश्वं रक्ष। एकं तथैव यदि सूक्तानि न समायन्ति, सूक्तानि वयं न जानीमः, तदा भागवते यथा अच्युतानन्दगोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः, सत्यं सत्यं वदाम्यहम्।
अतः परमात्मनः नामोच्चारणं हे अच्युत, हे आनंद वा अनंत, हे गोविंद, एतत् नामत्रयं एकेन भावेन एकेन एव विशेषणरूपेण संबोधनरूपेण अच्युत आनंद गोविंद इति परमात्मनः स्तवनं विधेयं। तदा परमात्मा स्पष्टं कथयति यद् मुच्यते नात्र संशयः, सः सर्वेभ्यः रोगेभ्यः मुक्तः भवति खलु। यदि अस्माकं मनः भगवत्याः पराम्बिकायाः चरणयोः, तदा भगवत्या एव कथितं रोगानशेषा नपहंसि तुष्टा, हे भगवती मार्कण्डेयः कथयति अशेषान् रोगान् तुष्टा सा सर्वान् रोगान् नाशयति। अतः एनं श्लोकं यथावसरम् अस्माभिः जप्यः, एषः श्लोकः जप्यः, एकं शक्यं चेत् सम्पुटितेन पाठेन भगवत्याः यः सप्तसतिपाठः तस्य पाठस्य आवर्तनं, तथैव उपसर्गान् शेषांस्तु महामारी समुद्भवान् इति नियमानुसारेण भगवत्याः महात्म्यम् उपसर्गान् शेषांस्तु तत्र महात्म्यं शृणुयान् मम इति स्मर्यते खलु। भगवत्याः यन्माहात्म्यम् अर्थात् सप्तसतिपाठः, सप्तशतिपाठः दुर्गासप्तशतिपाठः कर्तव्यः। इमानि आध्यात्मिकरक्षणोपायाः, इमे आध्यात्मिकरक्षणोपायाः सन्ति खलु। तथैव औषधं जाह्नवी तोयं वैद्यो नारायणो हरिः। अत्र गङ्गा गङ्गेति यो ब्रूयात् यथा वयं जानीमः, तथैव शक्यं चेत् प्रतिदिनं किञ्चित् किञ्चित् जलं परिवारे किञ्चित् जलं प्रातःकाले एव भगवत् अर्चनानन्तरं स्नान तत्र यद् परमात्मनः स्नानावसरे उपयुङ्क्तं यज्जलं तत् चरणामृतमेव गङ्गाजलं तज्जलम् अस्माभिः सर्वैरपि अकालमृत्युहरणं सर्वव्याधिनिवारणं देवपादोदकन्तीर्थं जठरे धारयाम्यहम् इनं भावं पुनरीकृत्य अस्माभिः संस्थापनीयं। तथैव औषधं जाह्नवी तोयं वैद्यो नारायणो हरिः। नारायणं वयं प्रतिदिनं प्रातः सायञ्च प्रार्थनां कुर्मः हे वैद्य, यतो हि वैद्यो वैद्यस्सदा योगी विरहा माधवो मधुः इति वयं जानीमः। अपरः एकः प्रयोगः वर्तते ध्यानम् आसायम् इति किं, किन्तु उषःकाले भगवद्ध्यानं करणीयं। तथैव अपरः अपि एकः रक्षणोपायः प्राणायामः। प्राणायामेपि प्रायः पञ्चशः तथा प्राणायामाः सन्ति, तेषां साम्प्रतं यदि प्रतिदिनम् अस्माभिः अभ्यासः क्रियते चेत् सम्पूर्णतया रक्षणं वयं प्राप्तुं शक्नुमः। यथा भ्रामरीप्राणायामः मिनिटद्वयं, भस्रिकाप्राणायामः मिनिटद्वयं वा पञ्चनिमेषा मिनिटाद् अधिकं न, तथैव कपालभाति पञ्चमिनिटं यावत्, अनुलोमविलोमः प्राणायामः पञ्चनिमेषं यावत्, उज्जायीप्राणायामः मिनिटद्वयं, दीर्घश्वसनक्रिया च पञ्चनिमेषं यावत् वयं कर्तुं शक्नुमः कुर्मः। तदा प्राणायामादैभिः अपि क्रियाभिः वयं कोरोना विषाणु निवारणोपायाः ये सन्ति तेषां रक्षणोपायानां विषये योग्यं न्यायं दातुं शक्नुमः। अर्थात् प्राणायामेनापि सिद्धिर्भवति। तथैव एकः वर्तते सूर्यनमस्कारः, पञ्चनिमेषं यावत् सूर्यनमस्कारं कुर्मः, सायङ्काले प्रातःकाले च सर्वे भवन्तु सुखिनः,
सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। प्रार्थनां कुर्मः। यतो यतः समीहसे ततो नो अभयं कुरु, वयं जानीमः। अत्रापि प्रार्थनायामपि सा शक्तिः, प्रार्थनायामपि तथाविधम् अस्माकम् आध्यात्मिकं बलं तेन परमात्मा तुष्टः भवति, रक्षणं च करोति। तथैव एकः अन्यः अपि वर्तते, यज्ञो वै विष्णुः, यज्ञकरणं। यज्ञकरणेन पर्यावरणशुद्धिः। अतः यज्ञकरणं, यज्ञकर्मणि कदाचित् अधिकः कालः गच्छति चेत् नित्ययज्ञः, तस्य अनुष्ठानं तत्रापि अधिकः कालः गच्छति चेत् गृहे प्रातःकाले सायङ्काले च धूपकरणं, गुग्गुलं, तिलाः, सर्षपाः, अज्यं, गोघृतं, कर्पूरादिभिः विविधैः हवनीयपदार्थैः तत्र धूपकरणं, तेन धूपकरणेनापि आध्यात्मिकम् इदं कर्म। किन्तु केवलं धूपं कुर्मः, तत्र रक्षणोपायः अस्ति इति सत्यम्। अतः एभिः प्रकारैः वयं कोरोना विषाणु निवारणोपायाः ये सन्ति, तान् वयं यदि चरितार्थतां नयामः, कुर्मः, तदा स्वाभाविकं रक्षणं भवति। एकं किन्तु एते सर्वे तु आध्यात्मिकविषयाः सन्ति, अस्माभिः अवधानेनापि भाव्यं। सावधानं यदि सावधानता न, तदा स्वाभाविकतया कदाचित् दोषः समागच्छति। तर्हि सावधानताविषये किं चिन्तनीयम्? सावधानताविषये औषधीयद्रव्यैः पुनः पुनः हस्तप्रक्षालनं, यथा सेनेटैज़र्, तथैव वयं गृहेपि वयं रचयितुं शक्नुमः। किन्तु औषधीयद्रव्यैः पुनः पुनः हस्तप्रक्षालनं, एकं। द्वितीयं हस्तहस्तिक्रिया वर्ज्या, हस्तधुननं, हस्तमेलनं, हस्तहस्तिक्रिया सा सर्वथा वर्ज्या। यदि अनवधानतया हस्तहस्तिक्रिया, हस्तधुननं कृतमपि चेत् कृते च पुनः पुनः हस्तप्रक्षालनं। अस्माभिः गीतायां कुर्मोङ्गानीव सर्वशः यथा परमात्मना कथितं, तथैव मत्स्याः इव अस्माभिः हस्तस्पर्शे भीतैः भाव्यं, यतोहि हस्तस्पर्शेन अस्य रोगस्य वृद्धिर्भवति, अस्य रोगस्य आक्रमणं भवति, अयं रोगः स्वस्मिन्नपि आगच्छति। अतः सर्वथा हस्तस्पर्शे तु मत्स्याः इव वर्तितव्यम्। द्वितीयं मुखे मुखोच्छादकः यः पदार्थः, वस्त्रपदार्थः अथवा तु यद्वस्तु मास्क इत्यादि, सर्वथा मुखे धार्यः, यतोहि विषाणूनाम् आगमनं श्वसनक्रियया भवति। किन्तु मुखे एव वस्त्रं चेत् प्रक्षालितं, तत्र शुद्धः वायुः एव आभ्यन्तरं गच्छति इति कृत्वा। तथैव छिक्कावसरे हस्ताभ्यां छिक्कायाः ये च बिन्दवः उत वा यश्च वायुः, तस्य अवरोधनं करणीयं। हस्ताभ्याम् अवरोधनं कृतं, किन्तु तदा करणीयं छिक्कावसरे किञ्चित् दूरं गत्वा हस्ताभ्याम् अवरोधं कृत्वा तदनन्तरं छिक्का कृता, अतः हस्तप्रक्षालनम् अवश्यं करणीयं। बहिर्भ्रमणं सर्वथा वर्ज्यं। विपणितः आनीतानां पदार्थानां प्रक्षालनादिभिः इति कुत्रचित् शुष्ककरणं, कुत्रचित् प्रक्षालनं, कुत्रचित् वस्त्रेण एव तस्य प्रोच्छनं, कुत्रचित् तस्य निरीक्षणम्, एतत् यथा यथा आदिभिः इति कथने
पदार्थानां प्रक्षालनादिभिः क्रियाभिः स्वच्छतां विचिन्त्य एव विपणितः आनीतानां पदार्थानां उपयोगः एकं द्वितीयञ्च जलं सर्वथा उष्णीकृत्य वस्त्रपूतम् एव पिबेत् स्वच्छतायै सर्वथा लक्ष्यं देयं गृहस्य स्वच्छता कोलोनी सोसैटि स्वच्छता ग्रामस्य स्वच्छता इति अस्माभिः सर्वथा लक्ष्यं देयं तथैव अस्माकं कृते ये सर्वथा कार्यरताः ये सर्वथा स्वकीयां चिन्ताम् अकृत्वैव देशस्य रक्षणार्थं चिन्तां कुर्वन्तस्सन्ति वैद्यपरिचारिका लोकरक्षकाः स्वच्छताकर्मचारिणः तेषां कृतेपि अस्माभिः सर्वे सन्तु निरामयाः इति भावम् उररीकृत्य तेषां कृतेपि प्रार्थना करणीया अनेन प्रकारेण वयं यदि अवधानाः सावधानाः यदि भवामः तदा अयं कोरोना विषाणुः कदापि व्यापृतः न भविष्यति कदापि प्रसृतः न भविष्यति अस्माकम् उपरि आक्रमणं न करिष्यति तस्य निवारणं भविष्यति इमे यथायथं यथावसरं यथाहं जानामि तथा प्रायः रक्षणोपायाः निगदिताः अस्तु नमो नमः प्रणमामि।